श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। प्लवमानं तु तं दृष्ट्वा सिंहिका नाम राक्षसी प्लवमानं तु तं दृष्ट्वा सिंहिका नाम राक्षसी मनसा चिन्तयामास प्रवृद्धा कामरूपिणी मनसा चिन्तयामास प्रवृद्धा कामरूपिणी प्लवमानं तु तं दृष्ट्वा सिंहिका नाम राक्षसी मनसा चिन्तयामास प्रवृद्धा कामरूपिणी। अद्य दीर्घस्य कालस्य भविष्याम्यहमाशिता अद्य दीर्घस्य कालस्य भविष्याम्यहमाशिता इदं हि मे महत्सत्त्वम् चिरस्य वशमागतम् इदं हि मे महत्सत्त्वम् चिरस्य वशमागतम् अद्य दीर्घस्य कालस्य भविष्याम्यहमाशिता इदं हि मे महत्सत्त्वम् चिरस्य वशमागतम् इति सञ्चिन्त्य मनसा छायामस्य समाक्षिपत् इति सञ्चिन्त्य मनसा छायामस्य समाक्षिपत् छायायां गृह्यमाणायां चिन्तयामास वानरः छायायां गृह्यमाणायां चिन्तयामास वानरः इति सञ्चिन्त्य मनसा छायामस्य समाक्षिपत् छायायां गृह्यमाणायां चिन्तयामास वानरः समाक्षिप्तोऽस्मि सहसा पङ्गुकृतपराक्रमः समाक्षिप्तोऽस्मि सहसा पङ्गुकृतपराक्रमः प्रतिलोभेन वातेन महानौरिव सागरे प्रतिलोमेन वातेन महानौरिव सागरे समाक्षिप्तोऽस्मि सहसा पङ्गुकृतपराक्रमः प्रतिलोमेन वातेन महानौरिव सागरे तिर्यगूर्ध्वमधश्चैव वीक्षमाणस्ततः कपिः तिर्यगूर्ध्वमधश्चैव वीक्षमाणस्ततः कपिः ददर्श समहत्सत्त्वम् उत्थितं लवणाम्भसः ददर्श समहत्सत्त्वम् उत्थितं लवणाम्भसः तिर्यगूर्ध्वमधश्चैव वीक्षमाणस्ततः कपिः ददर्श समहत्सत्त्वम् उत्थितं लवणाम्भसः तद्दृष्ट्वा चिन्तयामास मारुतिर्विकृताननम् तद्दृष्ट्वा चिन्तयामास मारुतिर्विकृताननम्
विकृताननम् मारुतिर्विकृताननम् कपिराजेन कथितम् कविराजेन कथितम् सत्त्वम् अद्भुतदर्शनम् सत्त्वम् अद्भुतदर्शनम् कपिराजेन कथितम् कविराजेन कथितम् सत्त्वम् अद्भुतदर्शनम् सत्त्वम् अद्भुतदर्शनम् तद्दृष्ट्वा चिन्तयामास मारुतिर्विकृताननम् कविराजेन कथितम् सत्त्वम् अद्भुतदर्शनम् छायाग्राहि महावीर्यम् छायाग्राहि महावीर्यम् तदिदं नात्र संशयः तदिदं नात्र संशयः छायाग्राहि महावीर्यम् छायाग्राहि महावीर्यम् तदिदं नात्र संशयः तदिदं नात्र संशयः सता बुद्ध्वार्थतत्त्वेन सदा बुद्ध्वार्थतत्त्वेन सिंहिकां मतिमान् कपिः सिंहिकामतिमान् कपिः सता बुद्ध्वार्थतत्त्वेन सदा बुद्ध्वार्थतत्त्वेन सिंहिकां मतिमान् कपिः सिंहिकामतिमान् कपिः छायाग्राहि महावीर्यम् तदिदं नात्र संशयः सदा बुद्ध्वार्थतत्त्वेन सिंहिकामतिमान् कपिः व्यवर्धतमहाकायः व्यवर्धतमहाकायः प्रावृषीव वलाहकः प्रावृषीव बलाहकः व्यवर्धतमहाकायः व्यवर्धतमहाकायः प्रावृषीव बलाहकः प्रावृषीव बलाहकः तस्य साकायमुद्वीक्ष्य तस्य साकायमुद्वीक्ष्य वर्धमानं महाकपेः वर्धमानं महाकपेः तस्य साकायमुद्वीक्ष्य तस्य साकायमुद्वीक्ष्य वर्धमानं महाकपेः वर्धमानं महाकपेः व्यवर्धतमहाकायः प्रावृषीव बलाहकः तस्य साकायमुद्वीक्ष्य वर्धमानं महाकपेः वक्त्रं प्रसारयामास वक्त्रं प्रसारयामास पातालान्तरसन्निभम् पातालान्तरसन्निभम् वक्त्रं प्रसारयामास वक्त्रं प्रसारयामास पातालान्तरसन्निभम् पातालान्तरसन्निभम् घनराजीव गर्जन्ति गणराजीव गर्जन्ति वानरं समभिद्रवत् वानरं समभिद्रवत् घनराजीव गर्जन्ति गणराजीव गर्जन्ति वानरं समभिद्रवत् वानरं समभिद्रवत् वक्त्रं प्रसारयामास पातालान्तरसन्निभम् गणराजीव गर्जन्ति वानरं समभिद्रवत् सददर्श ततस्तस्य सददर्श ततस्तस्य विवृतं सुमहन्मुखम् विवृतं सुमहन्मुखम् सददर्श ततस्तस्य सददर्श ततस्तस्य विवृतं सुमहन्मुखम् विवृतं सुमहन्मुखम् कायमात्रं च मेधावी कार्यमात्रं च मेधावी मर्माणि च महाकपिः मर्माणि च महाकपिः कायमात्रं च मेधावी कार्यमात्रं च मेधावी मर्माणि च महाकपिः मर्माणि च महाकपिः सददर्शतस्तस्य विवृतं सुमहन्मुखम् कार्यमात्रं च मेधावी मर्माणि च महाकपिः सतस्य विवृते वक्त्रे सतस्य विवृते वक्त्रे वज्रसंहननः कपिः वज्रसंहननः कपिः सतस्य विवृते वक्त्रे सतस्य विवृते वक्त्रे वज्रसंहननः कपिः वज्रसंहननः कपिः संक्षिप्य मुहुरात्मानं संक्षिप्य मुहुरात्मानम् निपपात महाबलः निपपात महाबलः संक्षिप्य मुहुरात्मानं संक्षिप्य मुहुरात्मानम् निपपात महाबलः निपपात महाबलः सतस्य विवृते वक्त्रे वज्रसंहननः कपिः संक्षिप्य मुहुरात्मानम् निपपात महाबलः
आस्येतस्या निमज्जन्तम् आस्येतस्या निमज्जन्तम् ददृशुः सिद्धचारणाः ददृशुः सिद्धचारणाः आस्येतस्या निमज्जन्तम् आस्येतस्या निमज्जन्तम् ददृशुः सिद्धचारणाः ददृशुः सिद्धचारणाः ग्रस्यमानं यथा चन्द्रम् ग्रस्यमानं यथा चन्द्रम् पूर्णं पर्वणि राहुणा पूर्णं पर्वणि राहुणा ग्रस्यमानं यथा चन्द्रम् ग्रस्यमानं यथा चन्द्रम् पूर्णं पर्वणि राहुणा पूर्णं पर्वणि राहुणा आस्येतस्या निमज्जन्तम् ददृशुः सिद्धचारणाः ग्रस्यमानं यथा चन्द्रम् पूर्णं पर्वणि राहुणा ततस्तस्या नखैस्तीक्ष्णैः ततस्तस्या नखैस्तीक्ष्णैः मर्माणि वानरः मर्माणुत्कृत्य वानरः ततस्तस्या नखैस्तीक्ष्णैः ततस्तस्या नखैस्तीक्ष्णैः मर्माण्युत्कृत्य वानरः मर्माण्युत्कृत्य वानरः उत्पपाताथ वेगेन उत्पपातात् वेगेन मनः सम्पात विक्रमः मनः सम्पाद विक्रमः उत्पपाताथ वेगेन उत्पपातात् वेगेन मनः सम्पात विक्रमः मनः सम्पाद विक्रमः ततस्तस्या नखैस्तीक्ष्णैः मर्माण्युत्कृत्य वानरः उत्पपातात् वेगेन मनः सम्पाद विक्रमः तां तु दृष्ट्या च धृत्या च तां तु दृष्ट्या च धृत्या च दाक्षिण्येन निपात्य हि दाक्षिण्येन निपात्य हि तां तु दृष्ट्या च धृत्या च तां तु दृष्ट्या च धृत्या च दाक्षिण्येन निपात्य हि दाक्षिण्येन निपात्य हि स कपि प्रवरो वेगाद् सदविप्रवरो वेगात् ववृधे पुनरात्मवान् ववृधे पुनरात्मवान् स कपि प्रवरो वेगाद् सदविप्रवरो वेगात् ववृधे पुनरात्मवान् ववृधे पुनरात्मवान् तां तु दृष्ट्या च धृत्या च दाक्षिण्येन निपात्य हि स कविप्रवरो वेगात् ववृधे पुनरात्मवान् हृतहृत्सा हनुमता कृतहृत्सा हनुमता पपात विदुराम्भसे पपात विदुराम्भसि हृतहृत्सा हनुमता कृतहृत्सा हनुमता पपात विधुराम्भसे पपात विदुराम्भसि स्वयंभुवैव हनुमान् स्वयंभुवैव हनुमान् सृष्टस्तस्या विनाशने सृष्टस्तस्या विनाशने स्वयंभुवैव हनुमान् स्वयंभुवैव हनुमान् सृष्टस्तस्या विनाशने सृष्टस्तस्या विनाशने हृदहृत्सा हनुमता पपात विदुराम्भसि स्वयंभुवैव हनुमान् सृष्टस्तस्या विनाशने तां हतां वानरेणाशु तां हतां वानरेणाशु पतितां वीक्ष्य सिंहिकां पतितां वीक्ष्य सिंहिकां तां हतां वानरेणाशु तां हतां वानरेणाशु पतितां वीक्ष्य सिंहिकां पतितां वीक्ष्य सिंहिकां भूतान्याकाशचारिणी भूतान्याकाशचारिणी तमोचु प्लवगोत्तमम् तमोजो प्लवगोत्तमम् भूतान्याकाशचारिणी भूतान्याकाशचारिणी तमोचु प्लवगोत्तमम् तमोजो प्लवगोत्तमम् तां हतां वानरेणाशु पतितां वीक्ष्य सिंहिकां भूतान्याकाशचारिणी तमोजो प्लवगोत्तमम् भीममद्य कृतं कर्म भीममद्य कृतं कर्म महत्सत्त्वं त्वया हतम् महत्सत्त्वं त्वया हतम् भीममद्य कृतं कर्म भीममद्य कृतं कर्म महत्सत्त्वं त्वया हतम् महत्सत्त्वं त्वया हतम् साधयार्थम् अभिप्रेतम् साधयार्थम् अभिप्रेतम् अरिष्टं प्लवताम्बर अरिष्टं प्लवताम्बर
वर साधयार्थम् अभिप्रेतम् साधयार्थम् अभिप्रेतम् अरिष्टं प्लवतां वर अरिष्टम् प्लवतां वर भीममद्यकृतं कर्म महत्सत्त्वं त्वया हतम् साधयार्थम् अभिप्रेतम् अरिष्टं प्लवतां वर यस्य त्वेतानि चत्वारि यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव वानरेन्द्र यथा तव यस्य त्वेतानि चत्वारि यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव वानरेन्द्र यथा तव स्मृतिर्धृतिर्मतिर्दाक्ष्यम् स्मृतिर्धृतिर्मतिर्दाक्ष्यम् सकर्मसु न सीदति सकर्मसु न सीदति स्मृतिर्धृतिर्मतिर्दाक्ष्यम् स्मृतिर्धृतिर्मतिर्दाक्ष्यम् सकर्मसु न सीदति सकर्मसु न सीदति यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव स्मृतिर्धृतिर्मतिर्दाक्ष्यम् सकर्मसु न सीदति सतै सम्भावितः पूज्यैः सतै सम्भावितः पूज्यैः प्रतिपन्न प्रयोजनः प्रतिपन्न प्रयोजनः सतै सम्भावितः पूज्यैः सतै सम्भावितः पूज्यैः प्रतिपन्न प्रयोजनः प्रतिपन्न प्रयोजनः जगामाकाशमाविश्य जगामाकाशमाविश्य पन्नगाशनवत्कपिः पन्नगाशनवत्कपिः जगामाकाशमाविश्य जगामाकाशमाविश्य पन्नगाशनवत्कपिः पन्नगाशनवत्कपिः सतै सम्भावितः पूज्यैः प्रतिपन्न प्रयोजनः जगामाकाशमाविश्य पन्नगाशनवत्कपिः प्राप्तभूयिष्टपारस्तु प्राप्तभूयिष्टपारस्तु सर्वतः प्रतिलोकयन् सर्वतः प्रतिलोकयन् प्राप्तभूयिष्टपारस्तु प्राप्तभूयिष्टपारस्तु सर्वतः प्रतिलोकयन् सर्वतः प्रतिलोकयन् योजनानां शतस्यान्ते योजनानां शतस्यान्ते वनराजिं ददर्श सः वनराजिं ददर्श सः योजनानां शतस्यान्ते योजनानां शतस्यान्ते वनराजिं ददर्श सः वनराजिं ददर्श सः प्राप्तभूयिष्टपारस्तु सर्वतः प्रतिलोकयन् योजनानां शतस्यान्ते वनराजिं ददर्श सः ददर्श च पतन्नेव ददर्श च पतन्नेव विविधद्रुमभूषितम् विविधद्रुमभूषितम् ददर्श च पतन्नेव ददर्श च पतन्नेव विविधद्रुमभूषितम् विविधद्रुमभूषितम् द्वीपं शाखा मृगश्रेष्ठः दीपं शाखा मृगश्रेष्ठः मलयो पवनानि च मलयोपवनानि च द्वीपशाखा मृगश्रेष्ठः दीपं शाखा मृगश्रेष्ठः मलयो पवनानि च मलयोपवनानि च ददर्श च पतन्नेव विविधद्रुमभूषितम् दीपं शाखा मृगश्रेष्ठः मलयोपवनानि च सागरं सागरानूपम् सागरं सागरानूपम् सागरान् उपजान्द्रुमान् सागरान् उपजान्द्रुमान् सागरं सागरानूपम् सागरं सागरानूपम् सागरान् उपजान्द्रुमान् सागरान् उपजान्द्रुमान् सागरस्य च पत्नीनां सागरस्य च पत्नीनां मुखान्यपि विलोकयन् मुखान्यपि विलोकयन् सागरस्य च पत्नीनां सागरस्य च पत्नीनां मुखान्यपि विलोकयन् मुखान्यपि विलोकयन् सागरं सागरानूपम् सागरानुपजान्द्रुमान् सागरस्य च पत्नीनां मुखान्यपि विलोकयन् समहामेघसङ्काशम् समहामेघसङ्काशम् समीक्ष्यात्मानमात्मवान् समीक्ष्यात्मानमात्मवान् समहामेघसङ्काशम् समहामेघसङ्काशम्
समीक्ष्यात्मानमात्मवान् समीक्ष्यात्मानमात्मवान् निरुन्धतमिवाकाशम् निरुन्धतमिवाकाशम् चकारमतिवान्मतिम् चकारमतिमान्मतिम् निरुन्धन्तमिवाकाशम् निरुन्धन्तमिवाकाशम् चकारमतिमान्मतिम् चकारमतिमान्मतिम् स महामेघसङ्काशम् समीक्ष्यात्मानमात्मवान् निरुन्धन्तमिवाकाशम् चकारमतिमान्मतिम् कायवृद्धिम् प्रवेगम् च कायवृद्धिम् प्रवेगम् च मम दृष्ट्वैव राक्षसाः मम दृष्ट्वैव राक्षसाः कायवृद्धिम् प्रगेवम् च कायवृद्धिम् प्रवेगम् च मम दृष्ट्वैव राक्षसाः मम दृष्ट्वैव राक्षसाः मयि कौतूहलम् कुर्युः मयि कौतूहलम् कुर्युः इति मेने महाकपिः इति मेने महाकपिः मयि कौतूहलम् कुर्युः मयि कौतूहलम् कुर्युः इति मेने महाकपिः इति मेने महाकपिः कायवृद्धिम् प्रवेगम् च मम दृष्ट्वैव राक्षसाः मयि कौतूहलम् कुर्युः इति मेने महाकपिः ततः शरीरम् संक्षिप्य ततः शरीरम् संक्षिप्य तन्महीधरसन्निभम् तन्महीधरसन्निभम् ततः शरीरम् संक्षिप्य ततः शरीरम् संक्षिप्य तन्महीधरसन्निभम् तन्महीधरसन्निभम् पुनः प्रकृतिमापेदे पुनः प्रकृतिमापेदे वीतमोह इवात्मवान् वीतमोह इवात्मवान् पुनः प्रकृतिमापेदे पुनः प्रकृतिमापेदे वीतमोह इवात्मवान् वीतमोह इवात्मवान् ततः शरीरम् संक्षिप्य तन्महीधरसन्निभम् पुनः प्रकृतिमापेदे वीतमोह इवात्मवान् तद्रूपमति संक्षिप्य तद्रूपमपि संक्षिप्य हनुमान् प्रकृतौ स्थितः हनुमान् प्रकृतौ स्थितः तद्रूपमति संक्षिप्य तद्रूपमपि संक्षिप्य हनुमान् प्रकृतौ स्थितः हनुमान् प्रकृतौ स्थितः त्रीन् क्रमानिव विक्रम्य त्रीन् क्रमानिव विक्रम्य बलिवीर्य हरो हरिः बलिवीर्य हरो हरिः त्रीन् क्रमानिव विक्रम्य त्रीन् क्रमानिव विक्रम्य बलिवीर्य हरो हरिः बलिवीर्य हरो हरिः तद्रूपमति संक्षिप्य हनुमान् प्रकृतौ स्थितः त्रीन् क्रमानिव विक्रम्य बलिवीर्य हरो हरिः स चारुनानाविधरूपधारी स चारुनानाविधरूपधारी परं समासाद्य समुद्रतीरम् परं समासाद्य समुद्रतीरम् स चारुनानाविधरूपधारी स चारुनानाविधरूपधारी परं समासाद्य समुद्रतीरम् परं समासाद्य समुद्रतीरम् परैरशक्यं प्रतिपन्नरूपः परैरशक्यम् प्रतिपन्नरूपः समीक्षितात्मा समवेक्षितार्थः समीक्षितात्मा समवेक्षितार्थः परैरशक्यं प्रतिपन्नरूपः परैरशक्यम् प्रतिपन्नरूपः समीक्षितात्मा समवेक्षितार्थः समीक्षितात्मा समवेक्षितार्थः स चारुनानाविधरूपधारी परं समासाद्य समुद्रतीरम् परैरशक्यम् प्रतिपन्नरूपः समीक्षितात्मा समवेक्षितार्थः ततः सलम्भस्य गिरे समृद्धे ततः सलम्भस्य गिरे समृद्धे विचित्रकूटे निपपातकूटे विचित्रकूटे निपपातकूटे ततः सलम्भस्य गिरे समृद्धे ततः सलम्भस्य गिरे समृद्धे विचित्रकूटे निपपातकूटे विचित्रकूटे निपपातकूटे सकेतकोद्दालकनारिकेले सकेतकोदालकनारिकेले महाद्रिकूटप्रतिमो महात्मा महाद्रिकूटप्रतिमो महात्मा
सकेतकोद्दालक नारिकेले सकेतकोद्दालक नारिकेले महाद्रिकूट प्रतिमो महात्मा महाद्रिकूट प्रतिमो महात्मा ततस्सलम्बस्य गिरे समृद्धे विचित्रकूटे निपपातकूटे सकेतकोद्दालक नारिकेले महाद्रिकूट प्रतिमो महात्मा ततस्तु सम्प्राप्य समुद्रतीरम् ततस्तु सम्प्राप्य समुद्रतीरम् समीक्ष्य लङ्कां गिरिराजमूर्ध्नि समीक्ष्य लङ्कां गिरिराजमूर्ध्नि ततस्तु सम्प्राप्य समुद्रतीरम् ततस्तु सम्प्राप्य समुद्रतीरम् समीक्ष्य लङ्कां गिरिराजमूर्ध्नि समीक्ष्य लङ्कां गिरिराजमूर्ध्नि कपिस्तु तस्मिन्निपपात पर्वते कपिस्तु तस्मिन्निपपात पर्वते विधूय रूपं व्यथयन् मृगद्विजान् विधूय रूपं व्यथयन् मृगद्विजान् कपिस्तु तस्मिन्निपपात पर्वते कपिस्तु तस्मिन्निपपात पर्वते विधूय रूपं व्यथयन् मृगद्विजान् विधूय रूपं व्यथयन् मृगद्विजान् ततस्तु सम्प्राप्य समुद्रतीरम् समीक्ष्य लङ्कां गिरिराजमूर्ध्नि कपिस्तु तस्मिन्निपपात पर्वते विधूय रूपं व्यथयन् मृगद्विजान् ससागरं दानवपन्नगायुतम् ससागरं दानवपन्नगायुधम् बलेन विक्रम्य महोर्मिमालिनम् बलेन विक्रम्य महोर्मिमालिनम् ससागरं दानवपन्नगायुतम् ससागरं दानवपन्नगायुधम् बलेन विक्रम्य महोर्मिमालिनम् बलेन विक्रम्य महोर्मिमालिनम् निपत्य तीरे च महोदधेस्तदा निपत्य तीरे च महोदधेस्तदा ददर्श लङ्काम् अमरावतीमिव ददर्श लङ्काम् अमरावतीमिव निपत्य तीरे च महोदधेस्तदा निपत्य तीरे च महोदधेस्तदा ददर्श लङ्काम् अमरावतीमिव ददर्श लङ्काम् अमरावतीमिव ससागरं दानवपन्नगायुधम् बलेन विक्रम्य महोर्मिमालिनम् निपत्य तीरे च महोदधेस्तदा ददर्श लङ्काम् अमरावतीमिव श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः इत्यार्षे श्रीमद् रामायणे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे सागरलङ्घनं नाम प्रथमः सर्गः जानकीकान्तस्मरणम् जय जय राम राम आञ्जनेयमूर्ति की